श्रीमद्भगवद्गीता। ओं श्री परमात्मने नमः। अध प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेदायुयुत्सवः मामका पाण्डवाश्चैव किम कुर्वद सञ्चयोवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्ततः आचार्यं उपशङ्कम्य राजा वचनमब्रवीत् पश्चैतां पाण्डुपुत्राणाम् आचार्यमगतिं च मुं व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासाः भीमार्जुनसमायुति युयुधानो विराडश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानक काशिराजश्च वीर्यवान् बुरुजित् कुन्दिभोजश्च चैप्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेया च सर्व एव महारथाः अस्माकं तु विशिष्टाये धान्निबोधति जोतम नायका मम सैन्यस्य सज्ञातं धान् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समदिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः सूरा मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं तद्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यदा भागम् अवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव कि तस्य सञ्जनयन् हर्षं गुरुवृद्धपितामहः सिंहनादं विनत्योचये शङ्खं दत्मौ प्रधाभवान् ततश्च शङ्का च वीर्यश्च बनवानककोमुखाः सकसैवाभ्यहन्यन्त शब्दस्तु मूलोऽभवत् ततस्वैधैर्हयैर्युक्ते मगधस्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्खौ प्रदत्मतुः पाञ्चजन्यं कृषिकेशो देवदत्तं धनञ्जयः भौण्ड्रं तत्मौ महाशङ्खं भीमकर्माविर्गोदरः अनन्तविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसखदेवश्च शुकोशनमणिपुष्पकौ काचच्च परमेश्वासः शिखण्डी च महारथः दृष्टदुद्युम्नो विराडश्च शाद्यकिच्चापराजितः धृतपदो द्रौपदेयाश्च सर्व च प्रतिबिभते सौभद्रश्च महाबाहुः शङ्खान् दद्मु पृथक् पृथक् स घोषो धार्तराष्ट्राणां हृदयानि व्यधारयत् नभश्च पृथिवीं चैव तुमूलो व्यनुनादयन् अध व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य पाण्डवः कृषिकेशं तदा वाक्यम् इदमागमहीपते